एकोनषष्टितमः सर्गः। अनन्तरकृत्य आलोचनम्। एतदाख्याय तत्सर्वं हनुमान् मारुतात्मजः भूयः समुपचक्राम वचनं वक्तुम् उत्तरम्। सफलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः शीलमासाद्य सीताया मम च प्रवणं मनः। तपसा धारयेन् लोकान् क्रुद्धो वा निर्दहेदपि सर्वथातिप्रवृद्धोऽसौ रावणो राक्षसाधिपः। यस्यास्तां स्पृश्यतो गात्रं तपसा न विनाशितं न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सती। जनकस्यात्मजा कुर्यात् यत्क्रोध कलुषीकृता न्याय्यं स्म तः वैदेह्य द्रष्टुं तौ पार्थिवात्मजौ। अहमेकोऽपि पर्याप्तः स राक्षसगणां पुरीं तां लङ्कां तरसा हन्तुं रावणं च महाबलम्। किं पुनः सहितो वीरैः बलवद्भिः कृतात्मभिः कृतास्त्रैः प्लवगैः शूरैर्भवद्भिर्विजयैषिभिः। अहं तु रावणं युद्धे ससैन्यं सपुरस्सरं सह पुत्रं वदिष्यामि सहोदरयुतं युधि। ब्राह्ममैन्द्रं च रौद्रं च वायव्यं वारुणं तथा यदि शक्रजितोऽस्त्राणि दुर्निरीक्ष्यानि संयुगे तान्यहं विधमिष्यामि हनिष्यामि राक्षसान्। भवतामभ्यनुज्ञातो विक्रमो मेरुणद्धीतं मया तुलाविसृष्टा हि शैलवृष्टिर्निरन्तरा देवानपि रणे हन्यात् किं पुनस्तान् निशाचरान्। सागरोऽप्यतियाद्वेलां मन्धर प्रचलेतपि न जाम्बवन्तं समरे कंसयेद् अरिवाहिनी। सर्वराक्षससङ्घानां राक्षसाये च पूर्वकाः अलमेको विनाशाय वीरो वालिसुतः कपिः। पनसस्योरुवेगेन नीलस्य च महात्मनः मन्दरोऽपि विशीर्येत किं पुनर्युधि राक्षसाः। सदेवासुरयक्षेषु गन्धर्वो रगपक्षिषु महीन्दस्य प्रतियोद्धारं शंसतद्विविधस्य वा। अश्विपुत्रौ महाभागा वेतौ प्लवगसत्तमौ एतयोः प्रतियोद्धारं न पश्यामि रणाजिरे। पितामहवरोत्सेकात् परमं धर्ममास्थितौ अमृतप्राशिनावेतौ सर्ववानरसत्तमौ। अश्विनोर्माननार्थं हि सर्वलोकपितामहः सर्वावध्यत्वमतुलमनयोर्दत्तवान् पुरा। वरोत्सेकेन मत्तौ च प्रमथ्य महतीं च मूम सुराणाममृतं वीरौ पीतवन्तौ प्लवङ्गमौ। एतावेव हि संक्रुद्धौ सवाजीरथकुञ्जरम् लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः। मयैव निहता लङ्का दग्धा भस्मीकृता पुनः राजमार्गेषु सर्वत्र नाम विश्रावितं मया। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः। अहं कौसलराजस्य दासः पवनसम्भवः हनुमानिति सर्वत्र नाम्ना विश्रावितं मया। अशोकवनिका मध्ये रावणस्य दुरात्मनः अधस्तां चिक्षुपावृक्षे साध्वी करुणमास्थिता राक्षसीभिः परिवृता शोकसन्तापकर्षिता मेघलेखा परिवृता चन्द्रलेखेव निष्प्रभा। अचिन्तायन्ती वैदेही रावणं बलदर्पितं पतिव्रता च शुश्रोणी अवष्टब्दा च जानकी। अनुरक्ता हि वैदेही रामं सर्वात्मना शुभा अनन्यचित्ता रामे च पौलोमीव पुरन्दरे। तदेकवास संवीता रजोध्वस्ता तथैव च शोकसन्तापदीनाङ्गी सीता भर्तुहिते रता। सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिर्दृष्टा हि प्रमदावने। एकवेणीधरादीना भद्रो चिन्तापरायणा अदशय्या विवर्णाङ्गी
पद्मिनीव हिमागमे रावणाद्रिनिवृत्तार्थामर्तव्यकृतनिश्चया कथञ्चिन्मृगशाभाक्षि विश्वासमुपपादिता तदा सम्भाषिता चैव सर्वमर्थं च दर्शिता रामसुग्रीव सख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिर्भर्तरि चोत्तमा यन्न हन्ति दशग्रीवं स महात्मा कृतागसं निमित्तमात्रं रामस्तु वदेदस्य भविष्यति सा प्रकृत्यैव तन्वङ्गी तद्वियोगाच्च कर्षिता प्रतिपत्पाठशीलस्य विद्येव तनुतां गता एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपाद्यताम् इति श्रीमद् रामायणे सुन्दरकाण्डे 59तमः सर्गः।